अस्य श्री आदित्यहृदयस्तोत्रमहामन्त्रस्य अगस्त्यो भगवान् ऋषिः अनुष्ठुप् श्रीसूर्यनारायणो देवता निरस्ताशेषविघ्नतया सर्वत्र जयसिद्ध्यर्थे जपे विनियोगः। ध्यानम् जयति जयति सूर्यः सप्तलोकैकदीपः किरणमृदिततापः सर्वदुःखस्य हर्ता अरुणकिरणगम्यश्चादिरादित्यमूर्तिः परम दिव्यम् भास्करम् तम् नमामि। ततो युद्धपरिश्रान्तम् समरे चिन्तया स्थितम् रावणम् चाग्रतो दृष्ट्वा युद्धाय समुपस्थितम् दैवतैश्च समागम्य द्रष्टुमभ्यागतो रणम् उपागम्याब्रवीद्रामम् अगस्त्यो भगवान् ऋषिः। राम राम महाबाहो शृणु गुह्यम् सनातनम् येन सर्वानरीन् वत्स समरे विजयिष्यसि। आदित्यहृदयम् पुण्यम् सर्वशत्रुविनाशनम् जयावहम् जपेन्नित्यम् अक्षय्यम् परमम् शिवम्। सर्वमङ्गलमाङ्गल्यम् सर्वपापप्रणाशनम् चिन्ताशोकप्रशमनम् आयुर्वर्धनमुत्तमम्। रश्मिमन्तम् समुद्यन्तम् देवासुरनमस्कृतम् पूजयस्व विवस्वन्तम् भास्करम् भुवनेश्वरम्। सर्वदेवात्मको ह्येषस्तेजस्वी रश्मिभावनः एष देवासुरगणान् लोकान् पादिगभक्तिभिः। एष ब्रह्मा च विष्णुश्च शिवस्कन्दः प्रजापतिः महेन्द्रो धनदत्कालो यमः सोमो ह्यपाम्पतिः। पितरो वसवः साध्या ह्यश्विनौ मरुदो मनुः वायुर्वह्निः प्रजाप्राणः ऋतुकर्ता प्रभाकरः। आदित्यः सविता सूर्यः खगः पूषा नभस्तिमान् सुवर्णसदृशो भानुः हिरण्यरेता दिवाकरः। हरिदश्वः सहस्रार्चिः सप्तसप्तिर्मरीचिमान् तिमिरोर्मकरः शम्भुः त्वष्टा मार्ताण्ड अंशुमान्। हिरण्यगर्भः शिशिरः तपनो भास्करो रविः अग्निगर्भोदिते पुत्रः शङ्खः शिशिरनाशनः। व्योमनाथस्तमो भेदी ऋग्यजुस्सामपारगः घनवृष्टिरवाम् मित्रो विन्ध्यवीथीप्लवङ्गमः। आतपी मण्डली मृत्युः पिङ्गलः सर्वतापनः कविर्विश्वो महातेजाः रक्तः सर्वभवोद्भवः। आतपी मण्डली मृत्युः पिङ्गलः सर्वतापनः कविर्विश्वो महातेजाः रक्तः सर्वभवोद्भवः। नक्षत्रग्रहताराणाम् अधिपो विश्वभावनः तेजसामपि तेजस्वी द्वादशात्मन्नमोऽस्तु ते। नमः पूर्वाय गिरये पश्चिमायाद्रये नमः ज्योतिर्गणानाम् पतये
दिनाधिपतये नमः जयाय जयभद्राय हर्यश्वाय नमो नमः नमो नमः सहस्रांशो आदित्याय नमो नमः नमः उग्राय वीराय सारंगाय नमो नमः नमः पद्मप्रबोधाय मार्ताण्डाय नमो नमः ब्रह्मेशाराच्युतेशाय सूर्यायादित्यवर्चसे भास्वते सर्वभक्षाय रौद्राय वपुषे नमः तमोघ्नाय हिमघ्नाय शत्रुघ्नायामिदात्मने कृतघ्नघ्नाय देवाय ज्योतिषां पतये नमः तप्तचामीकराभाय वह्नये विश्वकर्मणे नमस्तमोऽपि निघ्नाय रुचये लोकसाक्षिणे नाशयत्येष वैभूतम् तथैव सृजति प्रभुः पायत्येष तपत्येष वर्षत्येष गवस्थिभिः एष सुप्तेषु जागर्ति भूतेषु परिविष्टितः एष एवाग्निहोत्रम् च फलम् चैवाग्निहोत्रिणाम् वेदाश्च क्रतवश्चैव क्रतूनाम् फलमेव च यानि कृत्यानि लोकेषु सर्व एष रविप्रभुः येन वापस्सु कृच्छ्रेषु कान्तारेषु भयेषु च कीर्तयन् पुरुषः कश्चित् नावसीदति राघव पूजयस्वैरमेकाग्रः देवदेवम् जगत्पतिम् एतत् त्रिगुणितम् जप्त्वा युद्धेषु विजयिष्यसि अस्मिन् क्षणे महाबाहो रावणम् त्वम् वधिष्यसि एवमुक्त्वा तथागत्यो जगाम च यथागतम् एतत् श्रुत्वा महातेजा नष्टशोको भवत्तदा धारयामास सुप्रीतो राघव प्रयतात्मवान् आदित्यम् प्रेक्ष्य जप्त्वा तु परम् हर्षमवाप्तवान् त्रिराचम्य शुचिर्भूत्वा धनुरादाय वीर्यवान् रावणम् प्रेक्ष्य पृष्ठात्मा युद्धाय समुपागमत् सर्वयत्नेन महता वधे तस्य धृतो भवत् अथ रविरवतन्निरीक्ष्य रामम् मुदितमनाः परमम् प्रकृष्यमाणः निशिचरपति संक्षयम् विदित्वा सुरगणमध्यगतो वचस्त्वरेति भानो भास्करमार्ताण्ड